ॐ गजाननं भूतगणादिसेवितं कपित्वजम्बूफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वर पादपङ्कजम्। श्री दक्षिणामूर्ति स्तोत्रम्। विश्वं दर्पणदृश्यमाननगरीतुल्यं निजान्तर्गतं पश्यन् आत्मनि मायया बहिरिवोद्भूतं यदा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। बीजस्यान्तरिवाङ्कुरो जगदिदं प्राग्निर्विकल्प पुनः मायाकल्पितदेशकालकलना वैचित्र्यचित्रीकृतं मायावीव विजृम्भयत्यपि महायोगीव यः स्वेच्छया तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। यस्यैव स्फुरणं सदात्मकमसत् कल्पार्धकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् यत् साक्षात् करुणात् भवेत् पुनरावृत्तिर्भवाम्भोनिधौ तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। नानाछिद्रघटोदरस्थितमहादीपप्रभाभास्वरं ज्ञानं यस्य तु चक्षुरादिकरणाद्वारा बहिः स्पन्दते जानामीति तमेव भान्तमनु भात्ये तत्समस्तं जगत् तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः श्रीबालान्दजडोपमा स्वहमिति भ्रान्ता भृशं वादिनः मायाशक्तिविलासकल्पित महाव्यामोहसंहारिणे तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। राहुग्रस्तदिवाकरेन्दुसदृशो मायासमश्चादनात् सन्मात्राकरणोपसंहरणतो यो भूत्सुषुप्तो पुमान् प्राग्वस्वामिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। बाल्यादिष्वपि जाग्रदादिषु सदा सर्वास्वस्थावपि व्यावृत्त्या स्वनुवर्तमानमहमित्यन्तःस्फुरन् सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्बन्धतः शिष्याचार्यतया तदैव पुत्राद्यात्मानाभेदतः स्वप्ने जाग्रति वा एष पुरुषो माया परिभ्रामितः तस्मै श्री गुरुमूर्तये नम इदं। श्रीदक्षिणामूर्तये। भूरम्भास्य नलो नीलोऽम्बरमहार्णोऽधो विमांशु पुमां नित्या भाति चराचरात्मकमिदं यस्यैव मूर्त्यष्टकं नान्यत् किञ्चन विद्यते विमृशतां यस्मात् परस्मात् विभो तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादुमिष्वं स्तवे तेनास्य श्रवणादधर्तमननाद्यानात् सङ्कीर्तनात् सर्वात्मत्वमहाविभूतिसहितं स्वादीश्वरत्वं स्वतः सिद्ध्येत् तत्पुनश्चदा परिणतं चैश्वर्यमव्याहतम्। ॐ श्री दक्षिणामूर्तये नमः। ॐ श्री दक्षिणामूर्तये नमः। ॐ श्री दक्षिणामूर्तये नमः। सर्वमंगल।